शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्स्मे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः शमीहसे ततो नो अभयं पुरुषन्नः गुरुप्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितुर्गुरितानि पराशुं यतत्रं तन्याशुभः ॐ स्वस्ति स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातुः बृहस्पतिर्वामरुतः कृष्णमातरः शुभं यावानो विदधे कुजमयः अग्निर्वामनभः श्रोत्रचक्षुषो विश्वेनो देव अवशागमन्यः वदनं करणेभिः श्रवयाम देव रङ्गश्रेमाक्षविद्राः स्थिरैरङ्गैतुष्टभागं सुस्तनो गुरुवशे महिदेवहितं जदायुः शतमिन्दु शरदो वन्ति देव जत्रामश्चक्राजर्षन्दनो नाम्मामुद्रासो यत्र वितरो भवन्ति मानो ध्यायेर्गता दीर्घन्त्योः अदितिर्देवरतिरन्तरिक्षमग्निर्माता सविता सुपुत्रः विश्वे देव अदितिः पञ्चजना अदितिर्जातमदितिर्जन्त्वं माद्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्स्वे देवाः शान्तिब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि जतोजतः शमीहसे ततो नो भयं पुरुषन्नः पूर्वजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितुर्वानि परासुं शुभः नमामि शमीशाननिर्वाणरूपं गोविन्दावतं भवेदश्चरूपं निजं निर्गुणं निर्विकल्पं निरेहं गिराकाशमाकाशवासं भजेऽहं निराकारमोङ्कारमूलं तुरीयं गिराज्ञानगोतीतमीशं गिरीशं करालं महाकालकालं कृपालं गुणागार संसारपारं नतोऽहं तु सारादृशं काशगौरं नभीरं नमो भूतकोटिप्रभासे शरीरं सद्भालबालेन्दुकण्ठेन्दुकाचलभूषणेत्थं विशालं प्रियं शङ्करं सर्वनामं शूलनिर्मूलनं शूलवाणीं भजेऽहं भवानीपतिं भावगम्यं कलातीतकल्याणकलबान्धकारी सदा सच्चिदानन्ददाता नतोऽहं शराशरदुदासं बुद्धं विराजन्